इदानीम् इदानीं वक्तुं शक्नोति। अस्तु, सर्वेभ्यः नमो नमः, स्वागतम् अस्यां कक्षायाम्। इदानीं सरस्वती वन्दनां करिष्यति। किं नाम एतस्याः बालिकायाः नाम किं? दूर्वा। हा, अद्य दूर्वा सरस्वती वन्दन नहीं कराग्रे वसते भवतु। यत्किमपि नाम संस्कृतश्लोकः अस्ति चेत् आरम्भः तेन भवति, चिन्ता मास्तु। हरि ओम्। कराग्रे वसति लक्ष्मी करमूले सरस्वती कर्मध्ये तु गोविन्द प्रभाते करदर्शनो। हरि ओम्। शोभनम्, उत्तमम्। इतोपि कमपि श्लोकम्, और कोई श्लोक याद है? मंत्र? वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु देव सर्वकार्येषु सर्वदा सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरुदेव नमः। अलकाम। हाँ, अस्तु, नमो नमः। यदि एतस्य सज्जतां कारयति चेत् परश्वः यद् भविष्यति बौद्धिकसत्रं, तु तस्मिन् एतस्याः नाम सरस्वती वन्दनायां करोमि। एतावतान् श्लोकान् श्रावयति चेत् समीचीनं, समस्या नास्ति। सरस्वती वन्दनां न तु यत् गणेश वन्दना स्मरणे अस्ति वक्रतुण्ड महाकाय, तर्हि अभवत्। गणेश वन्दना बोल सकते हो। न, दूर्वायाः कृते अहं वदामि, सा वदिष्यति चेत् वदामि गणेश वन्दना अस्तु, शक्नोति। अस्तु अस्तु, चिन्ता मास्तु। अहं महोदय संस्थान गीतिका अहं गायितुम् इच्छामि। अच्छा, संस्थान गीतिकाम् एकवारं भवती अद्य एकम् आडियो माध्यमेन मां प्रेषयतु, तर्हि अहं नाम अस्माकं यः गणः अस्ति बौद्धिकगणः, तु तस्मिन् गणे अहं प्रेषयिष्यामि। यदि ते वदिष्यन्ति यत् समीचीनमस्ति चेत् भवत्याः नाम, यतोहि मम कार्यं केवलं जनानाम् अत्र संयोजनं करणीयमस्ति, मीटिंग् सञ्चालनं, तावदेव। अन्ये ये प्रशिक्षकाः सन्ति, नाम त्रयः इतोपि प्रशिक्षकाः सन्ति, तु ते सर्वेपि पश्यन्ति एकः नाम स्वागतभाषणम्, एकस्य सञ्चालनम्, एकस्य धन्यवादज्ञापनं। मम कार्यं केवलं जनानां योजनं करणीयम्, आन्लैन् माध्यमेन प्रसारणम्। अतः तेषाम् अनुमतिः आवश्यकी। तर्हि भवती एकवारम् आडियो प्रेषयतु मम पार्श्वे, अहं तेषां समूहे नाम तस्मिन् प्रेषयिष्यामि। यदि ते वदिष्यन्ति चेत् श्वः एव सूचयिष्यामि। अस्तु, अन्यः अपि कोऽपि एवम् अस्ति यत् स्वागतगीतम् अथवा किमपि कर्तुम् इच्छति, अनुभव कथनं नाम, यतोहि तस्य कृते सज्जता आवश्यकी भवति। तर्हि तावत् यदि भवन्तः सज्जतां कुर्वन्ति, श्वः एकः दिवसः अवशिष्टः अस्ति, परश्वः एव भविष्यति। अद्य रात्रौ अहं नाम फलकं निर्मीय प्रेषयिष्यामि। मङ्गलवासरे भवति। मङ्गलवासरे भविष्यति। इतोपि समयः तु यथा इदानीं कक्षा चलति तथैव। समयः तु एव अयमेव समयः भविष्यति। नमो नमः। कथमस्ति महोदय? सम्यक् अस्ति महोदय। सम्यक् अस्मि। अस्तु, नमो नमः महोदय। नमो नमः। तर्हि तावत् वयं किं किं पठितवन्तः गतदिवसेषु तत् वदन्तु एकमेकम्। उषा महोदय। ह्यः अहं न आगतवती, किन्तु अहम् इन्दिरानारायणन् भवत्याः समीपे ज्ञातवती। लङ्लकारं पाठितवान्। लङ्लकारम् अहं पठितवती किञ्चित् किञ्चित्।
पठितवान् पठितवती पठितवती लिखितवती गीतवती खादितवती एतत् अहम् इन्द्रभगिन्याः समीपे ज्ञातवती। अस्तु शोभनम्। एतत् धन्यवादः महोदय। तर्हि यावत् वयं पठितवन्तः गतदिवसे ततः अग्रे चलामः न? तत्र चतुर्थी पञ्चमी विभक्तेः आरम्भः करणीयः आसीत्। तु वयं नाम अहं तर्हि प्रेजेण्ट् करोमि। महोदय अत्र प्रेषितं गणमध्ये प्रेषितम् 8 दिनाङ्कस्य कोष्टकमध्ये स्त्रीलिङ्ग द्वितीया विभक्ति इति लिखितं परन्तु तृतीया विभक्ति एव अत्र अस्ति PDF मध्ये। PDF मध्ये आं महोदय। अस्तु अहं एकनिमेष। अष्टम दिने PDF में ना, अष्टम दिने PDF मध्ये ना। आम् महोदय। अस्तु नाम यतोहि यदहं प्राप्तवान् आसं तदेव अहं प्रेषितवान्। तर्हि येन माध्यमेन अहं पाठयन् अस्मि तस्य PDF अहं कृत्वा भवद्भ्यः सर्वेभ्यः अपि प्रेषयिष्यामि। इदानीं भवन्तः अपि सन्देशं कर्तुं शक्नुवन्ति यदि आवश्यकता। अस्तु तर्हि चतुर्थी विभक्तिः पञ्चमी विभक्तिश्च। तर्हि एतस्य वाचनं किञ्चिदेव अहं कारितवान् आसं, ततः अग्रे एकवारं पुनः कारयामि। रामाय रामाभ्यां रामेभ्यः, रामाय रामाभ्यां रामेभ्यः, चषकाय चषकाभ्यां चषकेभ्यः, बालकाय बालकाभ्यां बालकेभ्यः, छात्राय छात्राभ्यां छात्रेभ्यः, वृक्षाय वृक्षाभ्यां वृक्षेभ्यः, हस्ताय हस्ताभ्यां हस्तेभ्यः। एवमेव नाम यस्य कस्यापि तत्र नाम तत्र स्थाप्य वक्तुं शक्नुमः वयम्। अतः तदनुगुणं भवन्तः कर्तुं शक्नुवन्ति। तर्हि एकमेकं वाक्यं भवन्तः वदन्तु। अलका महोदय। पादः पादेन पादेन अत्र पादेन तु तृतीया अभवत्, अत्र चतुर्थी विभक्तेः। पादाय पादाभ्यां पादेभ्यः। आं शोभनं। जूली महोदय। आं महोदय। वृक्षाय वृक्षाभ्यां वृक्षेभ्यः। इंदिरा नारायणन महोदयी। जननी पुत्राय दुग्धं ददाति, जननी पुत्राभ्यां दुग्धं ददाति, जननी पुत्रेभ्यः दुग्धं ददाति। शोभनम्, उत्तमम्। उषा रामचंद्रन महोदय। महोदय। माता हस्ताभ्यां वस्त्रं प्रक्षालयति। उत्तमं, शोभनम्। यथा पादः चलति किं भविष्यति? वाक्यं निर्मीय कः वदिष्यति? गरुण मिश्र महोदय। गरुण मिश्र महोदय। छात्रः वृक्षाय जलं ददाति। उत्तमं। छात्रः वृक्षाय जलं ददाति। शोभनम्, उत्तमं। छात्रः वृक्षाभ्यां फलं ददाति, क्षमतां जलं ददाति। छात्रः वृक्षेभ्यः जलं ददाति। आम्, समीचीनम्, उत्तमम्। इदानीं पल्लवी महोदय।
वृक्षाय जलं ददाति। अरे माता ददाति, छात्रः ददाति, एकमेव वाक्यम्। इतोपि नवीनं किमपि वदतु। भवती किं ददाति, कस्मै ददाति, कस्यै ददाति तद् वदतु। यथा अहं भवत्यै उपहारं ददामि। अत्र भवत्यै तु नाम अभवत् स्त्रीलिङ्गे। चिन्तयतु कोऽपि अस्ति पुल्लिङ्गे, इदानीं पुल्लिङ्गाकारान्त पुल्लिङ्गस्य वार्ता चलति। यतः कस्यापि नाम स्वीकर्तुं शक्नोति। यथा रामः, अहं रामाय पुष्पं समर्पयामि अथवा पुष्पं ददामि। अस्तु। हाँ, श्वेता जी। सः देवाय नमति। न न न न न नमति अभवत् चेत् तत्र द्वितीया, सः देवं नमति। किन्तु नम तो स्वस्ति अलं किमस्ति तत्र? नमः, स्वस्ति, स्वाहा, स्वधा, अलं, वसड्योगाच्च। तर्हि नमः देवाय नमः, तस्मै देवाय नमः। तत्र नाम नमः नास्ति, नमामि, नमस्करोमि इति सर्वमपि अस्ति। तत्र द्वितीया विभक्तिः भविष्यति। स्वं बालकाय पुस्तकं ददाति। स्वं बालकाभ्यां पुस्तक। हाँ, द्वितीयं भवती उक्तवती त्वं ददाति। न महोदय, न। तर्हि त्वं ददासि न। ददाति, दत्तः, ददति, फिर ददत् नाम ददासि अथवा ददासि। एक निमेष, मयापि शिक्षकः बालकाय। हाँ, नमो नमः महोदय। वदतु। शिक्षकः बालकाय पारितोषिकं ददाति। शिक्षकः बालकाभ्यां पारितोषिकं दत्तः। शिक्षकः बालकेभ्यः पारितोषिकं ददति। हाँ, तत्र नाम ददासि एव भविष्यति, ददसि इति न, ददासि एव। ददाति, दत्तः, ददति, ददासि, दत्तः, दत्त, ददामि, दद्वः, दद्मः। तर्हि त्वं ददासि इति वदतु न, त्वं ददाति न। भवान् ददाति अथवा सः ददाति, त्वं ददासि। शिक्षकः बालकाय पारितोषिकं ददाति। आम्, आम्, शोभनं। नाम शिक्षकः बालकाभ्यां पारितोषिकं दत्तः। आम्, न शिक्षकः बालकाभ्यां नाम पश्यतु, कर्ता तु एकः एव अस्ति। बालकाभ्यां दत्तः न बालकाभ्यां दत्तवान् अथवा ददाति न, यत् किमपि करोति नाम तत्र कर्ता एकः, अतः कर्तानुगुणं न तत्र क्रिया भविष्यति। तर्हि तत्र कर्ता अस्ति प्रथमपुरुष एकवचने, यथा प्रथमपुरुष एकवचनस्य क्रिया भविष्यति। ददाति आएगा। आम्, ददाति आएगा। आम् महोदय, आम् महोदय, धन्यवाद। अस्तु, शोभनं। भवतां प्रयासं करोमि। वदतु। धेनुः मनुष्याय क्षीरं ददाति। धेनुः मनुष्याभ्यां क्षीरं ददाति। धेनुः मनुष्येभ्यः क्षीरं ददाति। आम्, शोभनम्। अहं प्रयासं करोमि। आम् आम्, वदतु। भक्ताः पूजकाय दक्षिणां यच्छन्ति। भक्ताः पूजकेभ्यः
पूजकाभ्यां भक्ताः पूजकेभ्यः दक्षिणां यच्छन्ति। आम्, शोभनम्। इदानीम् अकारान्तस्य परं वयम् इकारान्तस्य पठामः विभक्ति इत्यादिकं न। यथा रविः रवि इकारान्तः, तर्हि रवित्यस्य भविष्यति रवये रविभ्यां रविभ्यः, कवि कवये कविभ्यां कविभ्यः, हरि हरये हरिभ्यां हरिभ्यः, अतिथि अतिथये अतिथिभ्याम् अतिथिभ्यः, यति यतये यतिभ्यां यतिभ्यः, इतोपि मुनि मुनये मुनिभ्यां मुनिभ्यः। नाम एवं प्रकारेण तत्र रूपं चलिष्यति। ज्ञातवन्तः सर्वेपि? आं महोदय। तर्हि एकम् एकं वाक्यं यथा नाम गृहस्थः अतिथये जलपानं कारयति। गृहस्थः अथवा गृहस्थजनः अतिथये जलपानं कारयति अथवा जलपानं ददाति, जलं ददाति। लक्ष्मीः हरये दुग्धं ददाति। यत्किमपि नाम अत्र अभ्यासं तेनैव प्रकारेण कर्तुं शक्नुमः। यदि द्विवचने अस्ति चेत् तथैव रविभ्यां कविभ्यां हरिभ्याम् अतिथिभ्यां यतिभ्यां मुनिभ्यां। यथा कविः कविभ्याम् उपहारं ददाति, उपायनं ददाति। अथवा राजा राजा कविभ्यः उपहारं ददाति। राजा पूर्वं ददाति स्म खलु। तत्र बहवः राजाश्रिताः कवयः आसन्। राजा कविभ्यः उपहारं ददाति। एवमेव नाम अग्रे वाक्यानि भवितुं शक्नुवन्ति। तर्हि कानिचन वाक्यानि भवन्तः वदन्तु, तदनन्तरम् अग्रे चलामः। इंदिरा नारायणन महोदय। राजा कवये अंगीकारं यच्छति। राजा कविभ्याम् अंगीकारं यच्छति। राजा कविभ्यः अंगीकारं यच्छति। संजीवनी गौरे महोदय। नमो नमः महोदय। आम, नमो नमः। अहं गुरुभ्यः दक्षिणां ददामि। नृपतिः महर्षये ग्रन्थं समर्पयति। पुनः राक्षसाः यतिभ्यः क्रुध्यन्ति। राक्षसाः अतिथिभ्यः क्रुध्यन्ति। आम्, नाम क्रुध द्रुः इत्यादयः यातानां यं प्रति कोपः। आम्, यं प्रति कोपः भवति, क्रोध द्रुह असूया इत्यादिकं। ईर्ष्या नाम ईर्ष्या इति विचिन्त्य तत्र क्रोधः आगच्छति, असूया भवति, न निन्दाम् इच्छन्ति। एवमेव नाम अपमानयुक्तं यत् किमपि अस्ति तादृशाः धातवः तु तत्र पंचमी विभक्तेः प्रयोगः भवति। अरे न, चतुर्थी। यथा तत्र नमः स्वस्ति स्वाहा स्वधा अलम वसत् योगात् चतुर्थी भवति, तथैव क्रोध द्रुह इत्यादयः धातवः सन्ति। तत्रापि तेषामपि उपयोगे नाम स्थाने चतुर्थी विभक्तेः प्रयोगः भवति।
महोदय हाँ ओम गुरवे नमः हाँ ओम गुरुभ्यां नमः हम्म ओम गुरुभ्यः नमः आम्। सम्यक् अस्ति वा आम् दोषः भवति आम् किमर्थं दोषः ओम तु एकाक्षरमस्ति मन्त्रम् एकाक्षरमन्त्रः अस्ति तर्हि तत्र वारं वारं स्थापनस्य आवश्यकता अपि नास्ति द्वितीयं यदि स्थापयति अपि समस्या नास्ति ओम इत्यस्मिन् नाम अव्ययशब्दः इति चिन्तयन्तु न आम् तत्र नाम समस्या न भवति आम् महोदय धन्यवादः उषा रामचन्द्रन् महोदय जनकः यदि भिक्षां ददाति जनकः यदीभ्यां भिक्षां ददाति जनकः यदीभ्यः भिक्षां ददाति इंदिरा नारायणन् महोदय कौरवः पाण्डवान् अर्जुनाय ईर्ष्यति कौरवाः ईर्ष्यन्ति आम् अस्तु एकमेव वाक्यं पर्याप्तम् अर्जुन भीमाभ्यां तत्र नाम एकमपि वाक्यं पर्याप्तमस्ति आवश्यकता तथा नास्ति न संजीवनी गौरे महोदय अहं प्रयासं करोमि महोदय संजीवनी गौरे महोदय मन्त्री कवये प्रशस्तिपत्रं समर्पयति आम् स्नेहा सारङ्गर् महोदय एकमेव वाक्यम् एकमेकं सर्वे वदन्तु एकं द्वे वदन्तु सर्वे गीतमस्ति न एकमेकं वाक्यं वदिष्यन्ति चेत् बहूनि वाक्यानि भविष्यन्ति गीता सोलङ्की महोदय आं महोदय स्वश्रुः वध्वै कङ्कणानि ददाति तत्र वध्वे न आम् वध्वे आनन्द महोदय जी महोदय शिष्य गुरुवे दक्षिणां ददाति आम् शोभनम् उत्तमम् इदानीम् अलका महोदय रमा सेविकायै धनं ददाति रमा सेविकाभ्यः एकमेव वाक्यं पर्याप्तम् एक नाम अत्र केवलम् अभ्यासः अस्ति यत् भवन्तः ज्ञातवन्तः वा न तर्हि द्विवचनस्यपि प्रयोगं कर्तुं शक्नुवन्ति बहुवचनस्यपि किन्तु एकमेव वाक्यं वदन्तु न पल्लवी महोदय अन्येभ्यः अपि अवसरः स्यात् येन शिक्षकः कवये पुस्तकं ददाति शिक्षकः कविभ्यां पुस्तकं ददाति शिक्षकः कविभ्यः पुष्पं ददाति आनंद गोधाम गामकर महोदय अच्छा उक्तवान् भवान् तु पूजा शियोल महोदय शिक्षकः छात्राभ्यां वाक्यं ददाति वाक्यं पृच्छति उत्तमं धापू चौधरी गुरुवे वस्त्रं ददाति श्वेता वर्णवाल अहं मुने जलम् आनयामि अस्तु सम्यक् कार्यं करोति तर्हि तु संजीवनी गौरे महोदय राजा शत्रुभ्यः युध्यति आम् विवेक शुक्ल महोदय अन्तिमं वाक्यं भवान् वदतु अन्तिमस्थाने भवान् अन्तिमस्थाने अस्ति अन्तिमं वाक्यं विवेक शुक्ल जी तस्मै रसगोलकं रोचते विवेकाय तस्मै विवेकाय रसगोलकं रोचते अस्तु शोभनं चलामः अग्रे सत्रिप्रत्ययः क्रियायाः निरन्तरतां दर्शयितुं धातुना सह सत्रिप्रत्ययस्य प्रयोगः क्रियते परस्मैपदी धातुभ्यः सत्रिप्रत्ययः युज्यते इत्युक्ते आत्मनेपदी धातुभ्यः
प्रत्ययस्य प्रयोगः न भवति। मूलरूपेण प्रायः यदि भवति चेत् अग्रे पश्यामः, किन्तु मूलरूपेण तु न भवति। द्वितीयं क्रियायाः निरन्तरतां दर्शयति। यत् पठितवन्तः भवन्तः नाम आङ्ग्ले वदामः चेत् काण्टिन्यूवस् टेन्स्, तु सत्त्रिप्रत्ययः तदेव अस्ति। सत्त्रिप्रत्यय यत्र एतस्य उपयोगः भवति इत्युक्ते कण्टिन्यूवस्, कार्यं सततरूपेण चलति, निरन्तरं, नाम गतिमध्ये अस्ति न। यथा पठधातुः परस्मैपदी अस्ति, यतः तेन सत्त्रिप्रत्ययः योजनीयः। इदानीं धातुना सह सत्त्रिप्रत्ययस्य योजनेन केवलम् अत् इति अवशिष्यते। केवलम् अत् इत्युक्ते नाम यदि पुल्लिङ्गः शब्दः अस्ति, अत्र पठसत्रि इति अस्ति, सत्रि धातोः षकारस्य लशक्व तद्धितेति सूत्रमेकमस्ति पाणिनेः। तेन सूत्रेण षकारस्य लोपः षकारस्य इति संज्ञा, तस्य लोपः इत्यनेन सूत्रेण लोपः भवति। तर्हि अवशिष्टं यत् अभवत् तथा च ऋकारस्य अपि लोपः भवति। तर्हि आम्, उपदेशे अजनुनासिक आं शोभनं। तर्हि अत् इति अवशिष्टं केवलं भवति। तर्हि पठ अत् तदेव योजयित्वा नाम पठति इति भवति। किन्तु त्रिषु लिङ्गेषु अस्य भिन्नता भवति। नाम यदि पुल्लिङ्गे अस्ति चेत् पठन् इति भवति, स्त्रीलिङ्गे अस्ति चेत् पठन्ति, नपुंसकलिङ्गे अस्ति चेत् पठत् इति वयम् अग्रे पश्यामः। तस्य रूपाणि त्रिषु लिङ्गेषु त्रिषु वचनेषु सर्वासु विभक्तिषु च भवन्ति। इत्युक्ते त्रिषु लिङ्गेषु तु भवति एव, त्रिषु वचनेषु सर्वासु विभक्तिषु अपि भवन्ति। इत्युक्ते सर्वत्र प्रयोगं कर्तुं शक्नुमः। विशेषणस्य भवति न, विशेष्यानुगुणं विशेषणस्य प्रयोगः भवति। यल्लिङ्गं यद्वचनं या च विभक्तिः विशेष्यस्य, तल्लिङ्गं तद्वचनं सा च विभक्तिः विशेषणस्य, तथानुगुणम् अत्रापि सः नियमः अत्रापि निर्धारितः भवति न। अतः प्रथमा विभक्तौ एकवचने पुल्लिङ्गे पठन्, स्त्रीलिङ्गे पठन्ति, नपुंसकलिङ्गे पठत् च रूपं भवति। प्रथमा विभक्तौ त्रिषु लिङ्गेषु त्रिषु वचनेषु च रूपाणि। इदानीं पश्यन्, नाम पुल्लिङ्गे यदि पश्यामः चेत् पठन् पठन्तौ पठन्तः, स्त्रीलिङ्गे पठन्ति पठन्त्यौ पठन्त्यः। यथा नदी इत्यस्य भवति पठन्ति न, तर्हि पठन्ति नदी नद्यौ नद्यः, तथैव पठन्ति पठन्त्यौ पठन्त्यः। पठन् इत्यस्य नाम पुल्लिङ्गे, तर्हि यथा हलन्तरूपाणि चलन्ति तथानुगुणम् अत्रापि रूपं चलति। आम् आम्, यदा भवत् मूलशब्दः तत्रापि भवत् अस्ति न, भवत् तु तस्य पुल्लिङ्गे भवान् भवति। भवान् भवन्तु भवन्तः, उत्तमम् उक्तवान्। किन्तु मूलशब्दः अस्ति भवत्। तथैव अत्र अस्ति पठत्, पठत्, किन्तु त्रिषु लिङ्गेषु पठन् पठन्ति पठति इति भवति। नपुंसकलिङ्गे पठत् पठति पठन्ति। किञ्चिदेव परिवर्तनम् अस्ति, भवन्तः ध्यानेन पश्यन्ति चेत् समस्या न भविष्यति। मूलरूपेण द्विवचनस्य प्रयोगः न्यूनमेव भवति, केवलं ध्यानं दातव्यं भवति एकवचने बहुवचने च। नाम द्विवचनं त्यक्त्वा वयं पठितुं न शक्नुमः, द्विवचनं भवति, किन्तु आरम्भिके काले एकवचनस्य बहुवचनस्य एव प्रयोगः अधिकः करणीयः। यथा पठन् इत्युक्ते पठनकाले एकं कार्यं करोति तस्मिन्नेव समये, यथा द्वितीयं कार्यं त्वाल्यप्रत्ययस्य प्रयोगः भवति न। यथा छात्रः गच्छति पठति, छात्रः गत्वा पठति, तत्रापि कार्यं चलति न। अत्रापि किमस्ति, छात्रः, किन्तु एकं कार्यं समाप्य द्वितीयं कार्यं तत्र आरम्भं करोति, तस्मिन् त्वाल्यप्रत्ययोः मध्ये। अत्र किमस्ति, एकं कार्यं प्रथममपि कार्यं चलति, द्वितीयमपि कार्यं चलति। यथा छात्रः पठन् लिखति इत्युक्ते सः पठनमपि कुर्वन् अस्ति, लिखन् अपि अस्ति। छात्रः पठन् लिखति।
बालः लिखन् शृणोति इत्युक्ते बालः नाम यूट्यूब् माध्यमेन लिखन् अपि अस्ति शृण्वन् अपि अस्ति अतः छात्रः लिखन् शृणोति। शिशुः हसन् क्रीडति शिशुः एकः बालकः अस्ति सः हसति तथा च क्रीडति तर्हि शिशुः हसन् क्रीडति सः क्रीडन् हसति। एकः बालकः अस्ति सः किं करोति क्रीडन् हसति क्रीडन् अपि अस्ति हसन् अपि अस्ति अतः क्रीडन् हसति क्रीडन् पठति। एषः वदन् हसति एषः वदति तदनन्तरं हसति तदनन्तरं समाने काले एव तदनन्तरं न तस्मिन्नेव काले तस्मिन्नेव समये अतः अत्र सत्रि प्रत्ययस्य प्रयोगः अभवत्। भवान् हसन् गायति भवान् लिखन् पठति अत्र भवति वदिष्यामि चेत् स्त्रीलिङ्गे भविष्यति तर्हि तथानुगुणं भवन्तः वाक्यं वदन्तु। निन्दिरा नारायणन् महोदय जननी पचन्ती पुत्रीं पाठयति अत्र तु पचन्ति इति अभवत् तर्हि मया पचन्ती पाठयति अतः पूर्वं नाम स्त्रीलिङ्गस्य अपि पाठनं करणीयं भविष्यति। एक निमेष तर्हि तदपि अहं पाठयामि तथा यत् अनन्तरं भवन्तः त्रिषु लिङ्गेषु यदिच्छन्ति वक्तुं शक्नुवन्ति। नियमः अस्ति ति प्रत्ययतः पूर्वं ह्रस्वकारः अस्ति चेत् स्त्रीलिङ्गे नकारः नुम् करणीयः भवति। अतः पठ धातौ तत्र ति प्रत्ययतः पूर्वं ह्रस्वकारः अस्ति पठति न ठकारस्य अनन्तरम् अकारः एतदर्थम् अत्र नकारः भवति सूत्रेण। तर्हि अत्र भविष्यति स्त्रीलिङ्गे पठन्ति यथा पठन्ति दिव्यन्ति पचन्ति न क्रीडन्ति तत्र स्त्रीप्रत्ययेषु यदि पठामः चेत् तत्र लभ्यते। नियमः कः अन्यः कोऽपि स्वरः अस्ति चेत् आ इ उ ऊ इत्यादयः नकारः इत्युक्ते नुम् न करणीयः। कथम् उदाहरणं पश्यामः। यथा क्री धातुः अस्ति बालकः पठन् गच्छति बालकः पठन् गच्छति सम्यक्। इदानीम् अत्र केवलं स्त्रीलिङ्गस्य विषये चर्चा चलति पुल्लिङ्गे न पुल्लिङ्गे तु तथैव स्त्रीलिङ्गविषये अयं नियमः अस्ति। यदि करोति क्री धातुः अस्ति करोति तर्हि करोति इति प्रत्ययतः पूर्वम् ओकारः अस्ति अकारः नास्ति अतः अत्र कुर्वति इति भवति न कुर्वति। यथा सः कार्यं कुर्वति चलचित्रं पश्यति अथवा भोजनं निर्माति दूरवाणीं पश्यति भोजनं निर्मीय यत्किमपि करोति। तर्हि अयम् अभवत् अत्र कुर्वति। पश्यन्तु यदि ति प्रत्ययतः पूर्वं ह्रस्व अकारः अस्ति तर्हि नुम् आगमः मतलब हिंद्यामपि किंचित बोधयामि। यदि ति प्रत्यय से पहले ह्रस्व आकार होगा अर्थात ति प्रत्यय तिप प्रत्यय जो है ति इत्युक्ते तिप तिप्तझी तो यहाँ तिप प्रत्यय के पूर्व यदि आपको ह्रस्व आकार मिलता है तो वहां पर नकार का आगम होगा नकारः करणीयः भविष्यति। यदि ह्रस्वाकारः तत्र नास्ति तर्हि नकारः न भविष्यति। कथं न भविष्यति यथा करोति मूलरूपेण करोति अस्ति सः कार्यं करोति पठति। यदि कार्यं नाम वर्तमानसमयेपि चलति द्वितीयं कार्यमपि भवति तर्हि कार्यं करोति इत्यस्मिन् तीतः पूर्वम् ओकारः अस्ति ती से पहले ओकार है इसलिए यहाँ पर नकार का आगम नुम का आगम नहीं होगा। तर्हि सामान्यमेव कुर्वती क्री धातौ तत्र कुर्वती अन्यथा कुर्वन्ति यहाँ पर हो सकता था ओकारः अस्ति अतः कुर्वती इति अभवत्। छात्रा पठन्ति लिखति बालिका लिखन्ति शृणोति कन्या हसन्ति क्रीडति सा क्रीडन्ति पठति एषा वदन्ति हसति
भवती हसन्ती गायति पठन् हसन् क्रीडन् गच्छन् इति पुल्लिङ्गे तथैव पठन्ति लिखन्ति हसन्ति क्रीडन्ति वदन्ति गायन्ति पिबन्ति एवं प्रकारेण तत्र सत्रिप्रत्यययुक्तं स्त्रीलिङ्गस्य शब्दं योजयितुं शक्नुमः। एकवचनस्य द्विवचनस्य बहुवचनस्य प्रयोगः। तर्हि एकमेकं वाक्यम् इतोपि किञ्चित् अहं नपुंसकलिङ्गस्य अपि बोधयामि। गच्छति इत्युक्ते गमनकाले वाहनं गच्छत् पतति। अत्र नपुंसकलिङ्गस्य वाहनं गच्छत् पतति। तर्हि वाहनमस्ति नपुंसकलिङ्गे अतः गच्छति पतति तर्हि गच्छत् पतति। यानं पतत् नश्यति। चक्रं भ्रमत् पतति। पुष्पं विकसत् शोभते। मित्रं क्रीडत् हसति। यन्त्रं चलत् भवति। एवमेव एतस्य गच्छत् गच्छति गच्छन्ति पतत् पतति पतन्ति भ्रमत् भ्रमति भ्रमन्ति विकसत् विकसति विकसन्ति क्रीडत् क्रीडति क्रीडन्ति चलत् चलति चलन्ति। त्रिषु वचनेषु एवं प्रकारेण रूपाणि भविष्यन्ति। तर्हि भवन्तः वाक्यम् इदानीं वक्तुं शक्नुवन्ति। त्रिषु लिङ्गेषु नाम इदानीं भवन्तः स्वतन्त्राः कस्मिन्नपि लिङ्गे वक्तुं शक्नुवन्ति। तर्हि इन्दिरा महोदय भवती वदतु। जननी सारी बालकः हसन् क्रीडति। बालकः हसन् क्रीडति। अस्तु अन्यः कश्चित्? लता श्लोकान् पठत् पूजां कुर्वन्ति। पूजां करोति। पूजां करोति। सम्यक् महोदय। माता गायन्ति पाकं करोति। माता गायन्ति पाकं करोति। अस्तु शोभनम्। बालिका महोदय बालिका रुदति शालां गच्छति। बालिका रुदति शालां रुदति अत्र रुदति रुदति रुदन्ति होएगा आम रुदन्ति। अत्र एक निमेष रोदितिचं रुदति होगा ना। इकारः तु अस्ति तत्र एतस्मिन् विषये एक निमेषः अहमपि पश्यामि। रुद धातुः महोदय जी हलन्त भवति न रुद धातु तर्हि रुदन् सम्यक् अस्ति। रुदति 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 बोला वक्तुं यदि बालिका सम्यक् अस्ति। हाँ रुदन् रुदति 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 एव भविष्यति तत्र। बालिका रुदति शालां गच्छति। आम् यतोहि एतेन ज्ञानम् अस्ति किन्तु तथापि किम् अस्ति यत्र कुत्रापि व्याकरणं किमपि भिन्नमपि सूत्रं भवति न एक्सेप्शन्स् भवन्ति। अतः एकवारं दर्शनीयं भवति। सर्वस्मिन् समये स्मरणे न आगच्छति न। अतः एकवारम् अहं यद् वदामि यत् अन्यथा उक्तवान् हा एवं भवति किन्तु अनन्तरम् एवं भवेत् यत् एवं न भवति अहं वदामि न तर्हि तथा न भवेत्। एतदर्थमहं मध्ये मध्ये वदामि। अस्तु इदानीं वदिष्यति अलका महोदय। अध्यापिका लिखन्ति छात्रान् बोधयति। अध्यापिका लिखन्ति छात्रान् बोधयति। शोभनम् उत्तमम्। अन्यः इदानीं गीता टोले महोदय। अहं वदामि। अस्तु उषा महोदय वदतु। आम्रफलं दाळिमात् श्रेष्ठम्। भवती तु पञ्चमी विभक्तेः इदानीं प्रयोगं श्रावयति। अहं वदामि। हा वदतु। धेनुः अडन् तृणं खादति। धेनुः अडन् तृणं खादति। धेनुः अटन्। आम् धेनुः अटन्
तत्र किन्तु धेनु धेनु इति अभवत् स्त्रीलिङ्गे। स्त्रीलिङ्गे। ओ धेनुः अडन्ति आम् अडन्ति अडन्ति तृणं खादति। खादन्ति खादति। आम् वदामि वा? आम् वदतु वदतु महोदय। भगिनी भगिनी उपविशन्ति गायति। भगिनी उपविशन्ति गायति। उपविशन्ति गायति। गरुण मिश्रजी। बालकः रोदनं कुर्वन् चाकलेहं लेढि। रोदनं कुर्वन् चाकलेहं लेढि। आम् समीचीनं। भवान् नाम तत्र सकर्मक आम् सकर्मकम् अपि धातुं प्रयोगं कृत्वा यथा गतदिवसे जातमासीत् अभ्यासः उत्तमं समीचीनं वाक्यम्। अलका महोदय भवती। कर्मकरी वस्त्राणि प्रक्षालयन्ति स्वामिनीम् आह्वयति। कर्मकरी वस्त्राणि प्रक्षालयन्ति स्वामिनीम् आह्वयति। आम् आम् शोभनं। गीता सोलंकी महोदय। आं महोदय। जनकः मार्गं पश्यन् गच्छति। जनकः मार्गं पश्यन् गच्छति। आम् शोभनम्। इदानीम् अन्ये ये सन्ति ते न वदिष्यन्ति वा? श्वेताजी। अहं पुस्तकं क्रीणति गृहम् आगच्छामि। क्रीणति अस्ति चेत् कथं क्रीणाति भवति न? तर्हि आकारान्तः अस्ति अतः तत्र क्रीणाति एव भवति। क्रीणाति इत्युक्ते खरीदता है या खरीदती है। तर्हि तत्र क्रीणति। तर्हि तत्र क्रीणति इति भविष्यति। तदेव वदामि यत् तत्र नुम् आगमः न भविष्यति इति अहं वदामि। तत्र आकारः अस्ति यतः बालकः पश्यत् वदति। बालकः पश्यत् वदति। अस्तु। मल्लेश महोदय। गायिका वदतु वदतु महोदय वदतु। यः वदन् भवति सः वदेत् अनन्तरम्। अस्तु। गायिका शृण्वति गायति। तर्हि गायिका शृण्वति। तर्हि शृणोति शृण्वति। गायिका शृण्वति गायति। धन्यवादः। सुशील सिंह महोदय। सुशील महोदय। बालिका हसन्ती मोदकं खादति। बालिका हसन्ती मोदकं खादति। अस्तु। पल्लवी महोदय। पुत्रः हसित लिखति। पुत्रः हसन् लिखति। हसन् लिखति। आम्। बालिका शृण्वन्ती गच्छति। बालिका शृण्वन्ती गच्छति। अस्तु। एतावत् मन्ये एतानि वाक्यानि तु एतावतानि पर्याप्तानि एव न? अग्रे चलामः वयम्। कुत्र गतम्? इदानीं सोपसर्गाणां धातूनां तत्र प्रयोगः तत्र किं दृश्यते इति एकनिमेष अत्र अहं परिवर्तयामि।
तर्हि वयम् अत्र पश्यामः अत्र सोपसर्गाणां परस्मैपदीनां लङ्गरूपाणि सोपसर्गाणाम् इत्युक्ते उपसर्गसहितानां धातूनां तत्र कीदृशाः धातवः कीदृश्यः धातवः तत्र भवन्ति नाम तत्र परस्मैपदिनः परस्मैपदिनः तस्य लङ्गरूपाणि वयं पश्यामः तासां धातूनां लङ्गरूपाणि भूतकालप्रयोगः लङ् इत्युक्ते भूतकालः यः अतीतः पास्ट टेन्स् भक्तः देवं नमति भक्तः देवम् अनमत् प्रायशः तु एतत् प्रथमस्तरे पठितवन्तः एव किन्तु तथापि अहम् अत्र अस्ति अतः एकवारं वयं पठामः अत्र प्रथमं वाक्यं वर्तमानकाले लट्लकारे अस्ति प्रथमं वाक्यम् इत्युक्ते भक्तः देवं नमति द्वितीयं वाक्यं भूतकाले भूतकाले इत्युक्ते लङ्लकारे द्वितीयं वाक्यमस्ति लङ्लकारे इत्युक्ते भक्तः देवम् अनमत् कथं ज्ञानम् अभवत् अनमत् इत्यनेन द्वितीयवाक्ये नम् धातोः पूर्वम् अकारः दृश्यते इदानीं यथा महोदय पूर्वं श्वेता महोदय उक्तवती आसीत् न तत्र नम धातुः अस्ति किन्तु तत्र यदि एवं प्रयोगः भवति तदा द्वितीया विभक्तिः भवति उपसर्गपूर्वकम् अथवा एवं किमपि भवति नमः केवलम् अस्ति नमः तदा एव चतुर्थी नमस्करोति नमस्करोमि तदा द्वितीया सेवकः स्वामिनम् अवनमति सेवकः स्वामिनम् अवानमत् अत्र अव इति अभवत् अव इति उपसर्गः अस्ति नमति इत्यस्य अनमत् देखिए ध्यान दे करके करेंगे तो समस्या नहीं होगी अवनमति में अव उपसर्ग है और नमति आपका धातु हो गई अब यहाँ पर नमति का अनमत बनता है अनमत अपठत अगच्छत अलिखत अखादत अपिबत तो अब अव और अनमत जब जोड़ देंगे तो यहाँ पर संधि हो करके अवानमत इति भविष्यति अवनमत अवनमत इति न अवानमत ज्ञातवन्तः सर्वेपि इत्युक्ते सेवकः स्वामिनम् अवनमति सेवकः स्वामिनम् अवानमत् अत्र प्रथमवाक्ये वर्तमानकाले अव उपसर्गयुक्तं क्रियापदमस्ति यथा अवनमति अवनमति अतः द्वितीये वाक्ये यः अकारः आगतः सः उपसर्गात् परं धातोः पूर्वं च अस्ति यथा अवनम् अवानमत् उपसर्गेण सह अकारयोजनेन सन्धि आवश्यकः भवति सन्धिं कृतवन्तः का सन्धिः तत्र अभवत् कः सन्धिः दीर्घसन्धिः आम् दीर्घस्वरसन्धिः अभवत् तर्हि तत्र अवानमत् इति अभवत् तथैव कविः काव्यं विलिखति तत्र इत्यस्य भवति कविः काव्यं व्यलिखत् विलिखति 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 किन्तु वि लिखत् इत्यस्य भवति अलिखत् वि इत्युक्ते इकारस्य परम् अकारः आगच्छति तदा यणसन्धेः प्रयोगः भवति यकारः आगतः तर्हि व्यलिखत् व्यलिखत् अपकरोति अपाकरोत् निनदति न्यनदत् मन्ये अब अधुना तो इतोपि वक्तुं तावत् आवश्यकता नास्ति अथवा अस्ति भवन्तः स्वयमेव वदन्तु अस्ति आवश्यकता तावत् नाम भवन्तः तु ज्ञातवन्तः मन्ये अहम् एवं चिन्तयामि इत्युक्ते एवं नास्ति यत् न बोधयिष्यामि बोधनं चलति एव बोधयिष्यामि
किन्तु मम कथनस्य आशयः यत् ते एतावत् इदानीं भवन्तः ज्ञातवन्तः इति अहं तथैव उपसर्गयोगे लङ्गरूपाणि यथा भ्राता प्रातः काले प्रतिष्ठते तर्हि भ्राता प्रातः काले प्रातिष्ठत् अत्रापि अस्ति प्रथमवाक्ये वर्तमानकाले प्र उपसर्गयुक्तं क्रियापदं प्रतिष्ठति तिष्ठति इत्यस्य परिवर्तनं भविष्यति चेत् यथा पूर्वमेव अहम् उक्तवान् आसम् यत् कानि तत्र परिवर्तनं परस्मैपदधातूनाम् उपसर्गयुक्तं यदा भवति तदा तस्य परिवर्तनम् आत्मनेपदी धातोः भवति धातौ भवति तथा च आत्मनेपदी धातूनाम् उपसर्गपूर्वकं यदा भवति तदा यदा कदा तत्र परस्मैपदी अपि भवति परिवर्तनं तथैव अत्र अस्ति प्रतिष्ठति परस्मैपदे तिष्ठति आत्मनेपदी अभवत् प्रतिष्ठते अतः प्रतिष्ठते प्रा इति उपसर्गः अतिष्ठते इत्यस्य भविष्यति किम् अतिष्ठत् तर्हि प्रातिष्ठत् अभिदानीं भवन्तः एव वदिष्यन्ति भवन्तः वदन्तु अहं न वदिष्यामि इंदिरा नारायणन महोदय पठति क्षम्यताम् अपठत् प्रपठति प्रापठत् पठति अपठत् अभवत् प्रपठति प्रापठत् आं शोभनम् उत्तमम् इदानीं वदिष्यति श्वेता महोदय भवती वदतु दुष्टः अत्र नियमम् उल्लङ्घते तस्य तु दत्तमेव अस्ति दुष्टः नियमम् उदलङ्घत् तर्हि उतलङ्घते उल्लङ्घते उत अलङ्घत् उदलङ्घत् एतत् तु अभवत् शिष्यः गुरुम् अभिवन्दते एतस्य वदतु श्वेताजी शिष्य गुरुम् अभ्यवन्दते अभ्यवन्दत् अभ्यवन्दत् आं शोभनं तत्र तकार मध्ये हलन्त न भविष्यति अभिवन्दते अभ्यवन्दत् नेता सदा प्रभाषते कः वदिष्यति हस्तं कः उत्थापितवान् न दर्शयति गीता महोदय महोदय नेता सदा प्राभाषते न इंदिरा संजीवनी गौरे महोदय नेता सदा अप्रभाष्य नेता सदा प्राभाषत नेता सदा प्रभाषत यतो हि भाषते इत्यस्य अभाषत भवत् प्र इति पूर्वमेव अस्ति अतः प्र अभाषत प्राभाषत दानार्थे चतुर्थी विभक्तिः भवति भवन्तः कस्मै किं यच्छन्ति यथा गुरुः शिष्याय आशीर्वादं ददाति गुरुः शिष्याभ्याम् आशीर्वादं ददाति गुरुः शिष्येभ्यः आशीर्वादं ददाति तथैव यथा ददाति तथैव यच्छति यच्छतः यच्छन्ति यच्छ धातोः अपि प्रयोगः भवति नाम तथानुगुणं यथा भवन्तः इच्छन्ति स्वसौकर्यानुगुणं भवन्तः तत्र वक्तुं शक्नुवन्ति अस्तु तर्हि अहं किञ्चित् दर्शयामि यच्छति यच्छतः यच्छन्ति यच्छसि यच्छतः यच्छथ यच्छामि यच्छावः यच्छामः धातोः भवति ददाति दत्तः ददति तत्र ददति दत्तः ददन्ति इति न भवति अथवा ददाति न भवति ददाति दत्तः ददति ददासि दत्तः दत्थ ददामि दद्वः दद्मः इदानीं वाक्यप्रयोगं
वयं प्रायशः तु पठितवन्तः एव अद्यैव, यतोहि एतत् आसीत् द्वितीयदिवसस्य पूर्वं यदासीत् तत्तु वयम् इदानीमेव पठितवन्तः न, अतः पुनः वारं वारं पाठनस्य आवश्यकता तु नास्ति, किन्तु तथापि वयं परिवर्त्य पश्यामः। गुरुः शिष्यः उपदेशं ददाति। तर्हि कः वदिष्यति? संजीवनी महोदय। गुरुः शिष्याय उपदेशं ददाति। उषा रामचंद्रन महोदय। पितामहः पौत्राय आशीषं प्रददाति। अलका महोदय। धनिकः भिक्षुकाय भोजनं ददाति। धनिकः भिक्षुकाय भोजनं ददाति। शोभनम्। इंदिरा नारायणन महोदय। सैनिकाः देशाय युद्धं कुर्वन्ति। सैनिकाः देशाय युद्धं कुर्वन्ति। शोभनम्। आम्। तर्हि भवतां स्मरणे तदस्ति वा न, यत् अस्माकं तत्र बौद्धिकसत्रं परश्वः भविष्यति, तन्निमित्तं यः यत्किमपि श्रावयितुम् अथवा प्रस्तौतुम् इच्छति, गीताजयन्तीम् उपलक्ष्य तत्र गीता याः श्रीमद्भगवद्गीतायाः श्लोकानां वाचनमपि भविष्यति। तर्हि यः कोऽपि इच्छति 2-3 श्लोकान् तत्र श्रावयितुं शक्नोति, किन्तु तस्मिन् भाषा शुद्धता, उच्चारण शुद्धता भवेत् इति तस्य नियमः कश्चन। अलका महोदय। भगवद्गीता श्लोक 15 अध्याय। तर्हि तावत् मन्ये एतावदेव अहं विरमामि। किञ्चित् तत्र वयं परश्वः निमित्तं सज्जतां कुर्मः। महोदय 12 अध्याय अहं पठामि। कः उक्तवती? संपूर्ण अध्याय न तत्र एतावत् समयः नास्ति। न्यूनातिन्यूनं निमेषद्वयं, 2 मिनिट् न, अतः तर्हि भवद्भ्यः तावत् न्यूनः कालः अस्ति चेत् तथानुगुणं श्लोकद्वयं गीत्वा नाम सम्यक् तस्य उच्चारणं तथा च गानयुक्तं श्लोकं, केवलं श्लोकद्वयम्। अस्तु गीता महोदय भवती। अस्तु, अध्यायस्य नाम न, तत्र बाध्यता नास्ति, श्लोकः सम्यक् भवेत्। सर्वे मिलित्वा एक अध्याय का 15 अध्याय अच्छा है। 15 अध्याय 15 अध्याय 2 श्लोक समूहे, सर्वे मिलित्वा समूहे। तर्हि वयं श्वः तदेव कुर्मः न। श्वः गीता जयन्तीम् उपलक्ष्य तत्र कार्यक्रमः एव भविष्यति। अस्तु। तर्हि सज्जतां। मध्ये भविष्यामि, अतः अहं न शक्नोमि। अस्तु भवतु। 12 अध्याय छोटा है। 12, 15 दोनों नहीं है। 20 श्लोक है दोनों में समझते में। अस्तु, तर्हि अहं तत्र तस्य PDF प्रेषयिष्यामि। भवन्तः एकवारं स्मारयन्तु, अथवा यदि कस्यापि पार्श्वे अस्ति चेत् समूहे भवन्तः प्रेषयन्तु। अनन्तरं वयं 10 श्लोक अभी बोल सकते हैं हम, मैं और संजीवनी जी। 10 श्लोक हम बोल सकते हैं। केवलं श्लोकद्वयम्। इदानीं श्लोकद्वयं 5 श्लोकद्वयं श्रावयतु, यतोहि समयः अपि अधिकः न भवेत्। श्लोकद्वयं श्रावयतु, अनन्तरं वयं विरमामः। श्रावयतु। ओम श्री परमात्मने नमः। अथ 15 श्री भगवानुवाच। ऊर्ध्वमूलमदः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा
पुनः प्रवृद्धा विषयः प्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके रूपमस्तये हततोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनौ सुविरूढमूलम् मत्सङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ते भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसृता पुराणी। शोभनम्। धन्यवाद महोदय। अन्यः अपि कश्चित् श्रावयितुम् इच्छति? ऐसा हम लिस्ट में बोल सकते दोनों। किन्तु तावत् तथा समयः नास्ति न? समय का है। तदेव। धापु चौधरी एक एक श्लोक सबको देना, दो श्लोक सब दो श्लोक कल देखिए